ओम ओम अश्मन्नोर्जं पर्वते शिष्ट्रियाणां वाते पर्जन्यवरुणस्य तस्मै अभ्यवोषधेभ्यो वनस्पतिभ्योऽधिसंवृतान्तानयिषमोर्जं दत्तः मरुतस्तगुं नराणाः कस्मद्गं ते क्षतमं ते सुद्रच्छत यं विष्णु परिव्ययामसे पावको अस्मभ्यगं शिवो भव किमस्यत्वादरायुणाग्ने परिव्ययामसे पावको अस्मभ्यगं शिवो भव उपज्मन्नुपवेतसे वत्तरं नदीष्व अग्निपित्तामपामसि मण्डोतिपाभिराजहिषे मन्नो यज्ञं पावकवर्णगुं शिवं कृधे पावक आचितयं च कृपा कामन्नृतौषसो न भानुना तोर्वन्नया मन्नेतशस्य नोरण आयो गृणे ततदृशाणो अजरः अग्ने पादेव जिह्वया आदेवान् वक्षि यक्षि च सनः पावकदेदिवोऽग्ने देवागुं विहावः उपयज्ञगं हवित्सनः तपामि धन्ययनगं समुद्रस्य निवेशनम् अन्यन्ते अस्मत्तपन्तो हेतयः पावको अस्मभ्यगं शिवो भव नमस्ते हरसे शोचिषे नमस्ते अस्मत्तिषे अन्यन्ते अस्मत्तपन्तो हेतयः पावको अस्मभ्यगं शिवो भव नृषदेवटप्सुषदेवट्वनसदेवट्वर्हिषदेवट्सुवर्विदेवटो ये देवा देवानां यज्ञियानागुं संवत्सरेणमुपभागमासते अहुतादो अभिशो यज्ञे अस्मिन् स्वयं सुहत्वं मधुनो घृतस्य ये देवा देवेष्वति देवत्वमायं यं ब्रह्मणः पुर एतारो अन्यन्ते अस्मत्तपन्तो हेतयः पावको अस्मभ्यगं शिवो भव अग्नित्यग्नेन शोचिषा युगं सद्विश्वं यज्ञिणम् अग्निर्नोवगुं सतेरयिं सैनानीकेन सुविदत्रो अस्मे यष्टा देवागुम् आयजिष्ट स्वस्ति अदप्तो गोपावतनः परस्मा अग्निर्यमदुतरेव दिदिः ॐ शान्तिः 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 आपोरिष्टामयो भवस्तानवोर्जे दधातना महेरणाय चक्षसे यावश्चिमतमोरसस्तस्य भाजयते हनः उशतीरिव मातराः तस्मारङ्गमामवो यस्य क्षया आयजिन्वता आपो जनयथा चनः प्राणायामे विनियोगः विशिष्टायाम् अस्यां शुभतिथौ आचार्यादि पृथ्वीजानां सहायक जनानां भक्त जनानां च शुद्ध्यर्थं जननादि आशौ च श्रवणेऽपि एततो स्थिर प्रतिष्ठापन कर्म समाप्ति पर्यन्तम् आशौ च दोष निवृत्त्यर्थम् आयुः वर्चः यशः बल वृद्ध्यर्थं रक्षासूत्र पूजनं धारणं च करिष्ये वो अक्षते तगोळ्ळि ओम नमो अस्तु सर्पेभ्यो ये ते च पृथिवीमनो ये अंतरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये वा सूर्यस्य रश्मिषो येषा आमुक्तिकृतं तेभ्यः सर्पेभ्यो नमः यायिषवो यातु धानानां ये वा वनस्पतिं ननो ये वा आवटे शुचेरते तेभ्यः सर्पेभ्यो नमः रक्षासूत्रदेवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि।
आवाहयामि वासुकये नमः वासुकिम् आवाहयामि शङ्खपाला नमः शङ्खपालम् आवाहयामि गुलिका नमः गुलिकम् आवाहयामि कार्कोटका नमः कार्कोटकम् आवाहयामि धार्तराष्ट्रा नमः धार्तराष्ट्रम् आवाहयामि पद्मनाभा नमः पद्मनाभम् आवाहयामि आवाहित नवनागसहित रक्षासूत्रदेवताभ्यो नमः आसनार्थे क्षतान् समर्पयामि पादारविन्दयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि स्नपयामि स्नानम् ॐ आपोहिष्ठामयो भुवस्तानमोर्जे तदातन महेरणाय चक्षसे यावश्वतमो रसस्तस्य भागयते अनः उषतीरिव मातरः तस्मारङ्गमामवो यस्य क्षयाय जिन्वता आपो जनयथा चनः शुद्धोदकस्नानं समर्पयामि स्नानांग आचमनीयं समर्पयामि ॐ युवं वस्त्राणि पीवसावसाभेयवो रक्षिद्रामन्तमो सर्गाः तव आतिरतमृतानि विश्वरुतेन मित्रावरुणा सचेते वस्त्रयुग्मं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यक्षजं पुरस्तात् आयुष्यमुद्रियं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवीतार्थे क्षतान् समर्पयामि गन्धद्वारान्दुरा ईश्वरीं सर्वभूतानन्तानि होपक्वये श्रियं दिव्यपरिमळगन्धं धारयामि याजनेते पराजने दूर्वारोहन्तु पुष्पिणी तदाष्टपुण्डरी एकानि समुद्रस्य गहायिमे अलङ्करणार्थे क्षतान् समर्पयामि माल्यादीनि सुगन्धीनि मालत्यादीनि च मयि प्रभा मया हृतानि पूजार्थं पुष्पाणि प्रतिगृह्यतां पुष्पमालिकां समर्पयामि हरिद्राचूर्णं समर्पयामि कुङ्कुमचूर्णं समर्पयामि तथा नामपूजां करिष्ये ॐ अनन्ताय नमः ॐ नागाय नमः ॐ तक्षकाय नमः ॐ वासुकये नमः ॐ शङ्खपालाय नमः ॐ गुलिकाय नमः ॐ कार्कोटकाय नमः ॐ धार्तराष्ट्राय नमः ॐ पद्मनाभाय नमः नवनामसहित रक्षासूत्रदेवताभ्यो नमः नाम इन्द्रस्वामेन पञ्चदशेन मत्पुलिकं दासेन सगरेण रक्षा विश्वेत्ताते सोने शुक्लवाच्याय चकर्थमघवन्निन्द्रसन्वते पारावतं यत्पुरुषं वस्वपावृणोत्तरभाय ऋषिबन्धवे ॐ श्रिये दातश्रिया निर्याय श्रियं वयो आदरितृभ्यो दधाते श्रियं वसाना अमृतत्वमायन्वदन्ति सद्यः विदभ्यो न श्रिय एवैनं तच्छ्रियमादधाते सन्ततमृतावषट्भक्तं सन्धत्तं सन्धीयते पदया पशुभिः गजे एवं वेदा त्वं वेददन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् कर्पूरमूल नीराजनं दर्शयामि नीराजनानन्तरे आचमनीयं समर्पयामि आचमनानन्तरे परिमलपत्रपुष्पाणि समर्पयामि रक्षां धारयामि